ॐ। अस्य श्रीललितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप् छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटेति बीजं मध्यकूटेति शक्तिः शक्तिकूटेति कीलकं श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्ध्यद्वारा चिन्तितफलाव्याप्त्यर्थे जपे विनियोगः। लमित्यादि पञ्चपूजां कुर्यात्। ध्यानं सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरात् तारानायकशेखरां स्मितमुखीं मापीनवक्षोरुहां पाणिभ्यां मलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् पराम् अम्बिकाम्। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरा मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागा सौगन्धीकलसत्कजा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता। अष्टमी चन्द्रविभ्राजा दलिकस्थलशोभिता मुखचन्द्रकलङ्काभा मृगनाभिविशेषका वदनस्मरमाङ्गल्या गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरिवाहा चलन्मीनाभलोचना नवचम्पकपुष्पाभा नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणबासुरा कदम्बमञ्जरी क्लृप्ता कर्णपूरा मनोहरा ताटङ्कयुगलीभूता तपनोडुपमण्डला पद्मरागशिलादर्शा परिभाविकपोलभूः नवविद्रुमबिम्बश्री नक्कारीरदनच्चदा शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदा समाकर्षद्दिगन्तरा निजसल्लापमाधुर्या विनिर्भत्सिर्थकच्छपी मन्दस्मितप्रभापूरा मज्जत्कामेशमानसा अनाकलितसादृश्या चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्या सूत्रशोभितकन्दरा कनकाङ्गदकेयूरा कमनीयभुजान्विता रत्नग्रैवेयचिन्ताक लोलमुक्तापलान्विता कामेश्वरप्रेमरत्न मणिप्रतिपणस्थनी नाभ्यालवालरोमाली लतापलकुचद्वयी लक्ष्यरोमलतादारा तासमुन्नेयमध्यमा स्तनभारदनल्मध्या पट्टबन्धावलित्रया अरुणारुणकौसुम्भा वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्या रशनादामभूषिता कामेशज्ञातसौभाग्या मार्दवोरुद्वयान्विता माणिक्यमकुटाकारा जानुद्वयविराजिता इन्द्रगोपपरिक्षिप्ता स्मरतूणाभजङ्गिका गूढगुल्वा गूर्मपृष्ठ जयिष्णु प्रपदान्विता नखदीदिति सञ्चन्न नमज्जनथमो गुणा पदद्वयप्रभाजाला पराकृतसरोरुहा शिञ्जानमणिमञ्जीर मण्डितश्रीपदाम्बुजा मराली मन्दगमना महालावण्यशेवधिः सर्वारुणानवध्याङ्गी सर्वाभरणभूषिता शिवा कामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घाता स्तूयमानात्मवैभवा बण्डासुरवधोद्युक्ता शक्तिसेना समन्विता सम्पत्करी समारूढा सिन्दूरव्रजसेविता अश्वारूढाधिष्ठिताश्वा कोटिकोटिभिरावृता चक्रराजरथारूढा सर्वायुधपरिष्कृता गेयचक्ररथारूढा मन्त्रिणी परिसेविता किरिचक्ररथारूढा दण्डनाथा पुरस्कृता ज्वालमालिनिकाक्षिप्ता वह्निप्राकारमध्यगा बण्डसैन्ध्यवधोद्युक्ता शक्तिविक्रमहर्षिता नित्या पराक्रमाटोपा निरीक्षणसमुत्सुका बण्डपुत्रवधोद्युक्ता बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचिता विशङ्गावधुतोषिता विशुक्रप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोका कल्पितश्रीगणेश्वरा महागणेशनिर्भिन्ना विघ्नयन्त्रा प्रहर्षिता भण्डासुरेन्द्रनिर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलीनखोत्पन्ना नारायणदशाकृतिः महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्धा सबण्डासुरशून्यका ब्रह्मोपेन्द्रमहेन्द्रादि देवसंस्तुतवैभवा हरनेत्राग्निसंदग्धा कामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैक स्वरूपा मुखपङ्कजा कण्ठादः कटिपर्यन्ता मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्ना कट्यदो भागधारिणी मूलमन्त्रात्मिका मूल कूटत्रयकलेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थि विभेदिनी मणिपुरान्तरुदिता विष्णुग्रन्थि विभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थि विभेदिनी सहस्राराम्भुजारूढा सुधासाराभिवर्षिणी तडिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिकुण्डलिनी विसुतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरश्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकार निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभ लोभनाशिनी निःसंशया संशयघ्नी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचारा शमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वा मङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वा तन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरीश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्पा महाताण्डवसाक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटि योगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथ चक्रराजानिकेतना पार्वती पद्मनयना पद्मरागा समप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानागनरूपिणी ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरणी स्वपन्ती तैजसात्मिका सुप्ता प्रज्ञात्मिका तुर्या सर्वावस्थविवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोदानकरीश्वरी सदाशिवानुग्रहदा पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभा सहोदरी उन्मेषनिमिषोत्पन्ना विपन्ना भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा श्रुतिसीमन्तसिन्दूरी कृतपादाब्जधूलिका सकलागमसन्दोहा शुक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता नारायणी नादरूपा नामरूपा विवर्जिता ह्रीङ्कारी ह्रीमती हृद्या। हेयोपादेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किणिमेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसघ्नी रमा रमणलम्पटा। काम्या कामकलारूपा कदम्बा कुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेक्षी क्षेत्रक्षेत्रज्ञपालिनी। क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाला समर्चिता। विजया विमला वन्द्या वन्दारु जनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशा विमोचिनी। संवृता शेषपाषाण्ड सदाचारप्रवर्तिका। त्रापत्रयाग्निसन्तप्त समाह्लादनचन्द्रिका। तरुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्थल्पदलक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दलवीभूता ब्रह्माद्यानन्दसन्ततिः। परा प्रत्यक्षितिरूपा पश्यन्ती परदेवता। मध्यमा वैकरी रूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओढ्याणपीठनिलया बिन्दुमण्डलवासिनी। रहोयागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यः प्रसादिनी विश्व साक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्या परिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणा सुखदायिनी। नित्यषोडशिखारूपा श्रीकण्ठार्धा शरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यस्वरूपिणी। महाकामेश नयना कुमुदाह्लादकौमुदी। भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरां शिष्ठेष्टा शिष्ठपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिच्चक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजबृन्दानिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीममहिमा नित्या यौवना मदशालिनी। मधगोर्णितरक्ताक्षी मदपाटलगण्डभोः। चन्दनद्रवदिग्धाङ्गी चाम्पेया कुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौला मार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिधृतिः। शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रू शोभना सुरनायिका। कालकण्ठी कान्तिमती शोभिनी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना। कट्वाङ्घादिप्रहरणा वदनैका समन्विता। पायसान्नप्रिया त्वक्स्था पशुलोका भयङ्करी। अमृतादिमहाशक्ति समृता ढाकिनेश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया। दंश्रोज्ज्वलाक्षमालाधि रधरा रुधिरसंस्थिता। कालरात्राधिशक्षोभा वृत्तास्निघौदनप्रिया। महावीरेन्द्रवरदा राकिन्यम्बा स्वरूपिणी। मणिपुराब्जनिलया वदनत्रयसंयुता। वज्रादिकायुधोपेता डामर्याधिभिरावृता। रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा। शूलाध्यायुधसम्पन्ना पीतवर्णातिगर्विता। मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता। दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता। अङ्कुशादिप्रहरणा वरदादि निषेविता। मुग्धौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्ति समन्विता। हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्ला संस्थिता सर्वतोमुखी। सर्वौधनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधामतिर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिपुण्यलभ्या पुण्यश्रवणकीर्तना। पुलोमजार्चिता बन्धा मोचिनी बन्धुरालका। विमर्शरूपिणी विद्या व्यदादि जगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री दक्षयज्ञविनाशिनी। कात्यायनी कालहन्त्री कमलाक्षा निषेविता। ताम्बूलपूरिता मुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी। मैत्रादिवासनालाभ्या महाप्रलयसाक्षिणी। पराशक्ति परानिष्ठा प्रज्ञानाघनरूपिणी। माध्वीपानालसामत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणाला मृदुदोर्लता। महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करीभूता कमला कोटिसेविता। शिरस्थिता चन्द्रनिभा भालस्तेन्द्रुधनुः प्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दराहासोज्ज्वलन्मुखी। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। प्रतिपन्मुख्यराकान्ता तिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डा जननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्या पददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी रक्षरी दिव्यगन्धाढ्या सिन्धूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिच्छेद्य ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्य सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लृप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विघ्नात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्तिज्ञानशक्ति क्रियाशक्तस्वरूपिणी सर्वधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिर्रजा जैत्री लोकयात्रा विदायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्म्यैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दावलिप्रिया भाषारूपा बृहत्सेना भावाभावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्या दायिनी राज्यवल्लभा राजकृपा राजपीठ निवेशितनिजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरङ्गा बलेश्वरी साम्राज्यदायिनी सत्या संदासाघरमेकला दीक्षिता दैत्यशमनी सर्वलोकावशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्यानटेश्वरी मिथ्या जगदिधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टि पापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा भाग्याब्धिचन्द्रिका चित्ता केकी घना घना रोगपर्वतदम्भोलिर्मृत्युदारुकुठारिका माहेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डा मुण्डासुरनिषूदिनी क्षराक्षरात्मिका सर्वा लोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यम्बगा त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया विराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराध्या। मन्त्रिणी न्यस्तराज्यदोः त्रिपुरेशी जयत्सेनां निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूप सामरस्या परायणा कपर्दिनी कलामाला कामधुः कामरूपिणी कलानिधिः काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योति परन्धाम परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्र विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाग्ना प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धामा वैभवा वर्णरूपिणी जन्म मृत्युजरा तप्ता जनविश्रान्तिदायिनी सर्वोपनिषदो दुष्टा शान्त्यतीता कलात्मिका गम्भीरा गगनान्तस्था गर्विता गाननोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता कनत्कनकताटङ्का लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता मुग्धौषिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामश्रुधा श्रुतिः संसारपङ्कनिर्मग्ना समुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्मधारा धनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वादिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्यापददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदो मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्च प्रेतमञ्चादिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्दूककुसुमप्रख्या। बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघात्पुतचारित्र्या वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडद्वातीतरूपिणी अव्याजकरुणामूर्ति रज्ञानाद्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्य रूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां सहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवास्त्यसंवादे श्रीललितासहस्रनामस्तोत्रकथनं सम्पूर्णम्।